नमो नमः। सुप्रभातं भवतां सर्वेषां स्वागतं। मङ्गलेन आरम्भः अस्माकं पठनम्। ॐ ब्रह्मा रुद्रकुमारः हरिवरुणयमाः वह्निरिन्द्रकुबेरः चन्द्रादित्यौ सरस्वती उदधियुगनगाः वायुरुर्वीभुजङ्गाः सिद्धाः नद्योऽश्विनौ श्रीः दितिरदितिसुताः मातरश्चण्डिकाद्याः वेदास्तीर्थानि यज्ञाः गणवसुमुनयः स्वान्तु नित्यं ग्रहाश्च मनवे वाचस्पतये शुक्राय पराशराय ससुताय चाणक्याय च विदुषे नमोऽस्तु नयशास्त्रकर्तृभ्यः सकलार्थशास्त्रसारं जगति समालोक्य विष्णुशर्मा इदं तन्त्रैः पञ्चभिः एतत् चकार सुमनोहरं शास्त्रम्। अस्तु, तर्हि गतवर्गे ब्राह्मण ब्राह्मणी तयोः संवादं वयं श्रुतवन्तः। कथं ब्राह्मणी अवदत् यत् कथं प्रथमं तु यदाहं कस्मिंश्चित् स्थाने प्रावृट्टकाले व्रतग्रहणनिमित्तं कञ्चित् ब्राह्मणं वासार्थं प्रार्थितवान् इति वदति। तत्र एषः बृहत्स्विक् ताम्रचूडं वदति कथायां। ततश्च इत्युक्ते वासार्थं प्रार्थितवान्, यतः प्रव्राजकः एषः व्रतग्रहणनिमित्तं। ततश्च तद् वचनात् तेनापि शुश्रूषितः सुखेन देवार्चनपरः तिष्ठामि। अथ अन्यस्मिन् अहनि ततश्च तद्वचनात् तेनापि शुश्रुतिः सुखेन देवार्चनपरः तिष्ठामि। अतः अन्यस्मिन् अहनि अन्यस्मिन् दिने प्रत्यूषे इत्युक्ते प्रभाते, एतत् वयं दृष्टवन्तः गतवर्गे, पुनः एकवारं पश्यामः। प्रातःकाले प्रबुद्धः अहं ब्राह्मण ब्राह्मणी संवादः यदा भवति प्रातःकाले, तदा तत्र दत्तावद दत्तावधानः दत्तावधानः अहम् इत्युक्ते सावधानेन शृणोमि स्म। किं शृणोमि? तेषां संवादं शृणोमि, तयोः संवादं शृणोमि इति वदति। कथं शृणोमि इत्युक्ते अवधानेन, सावधानेन सम्यक् शृणोमि इति, दत्तावधानः शृणोमि इति। तत्र ब्राह्मणः आह, हे ब्राह्मणि, प्रभाते दक्षिणायनसङ्क्रान्तिः अनन्तदानफलदा भविष्यति। अयं मुहूर्तः दक्षिणायनसङ्क्रान्तिः इति कृत्वा, तत् तस्मिन् समये किञ्चित् दानं करोति चेत् अनन्तपुण्यं भवति इति अर्थः अस्ति। दक्षिण दक्षिणायनसङ्क्रान्तिसमये अनन्तदानफलदा सः सा सङ्क्रान्तिः इति भविष्यति इति वदति। तदहं तस्मात् अहं प्रतिग्रहार्थं ग्रामान्तरं यास्यामि इति वयं श्रुतवन्तः एतदपि। अहमपि क्वचित् गत्वा दानं स्वीकरोमि, येन अन्येषां लाभः भवति, वयमपि दानं कुर्मः इति एषः वदति, ब्राह्मणः पत्नीं वदति। त्वया अपि ब्राह्मणस्य एकस्य भगवतः सूर्यस्य उद्देशेन किञ्चित् भोजनं दातव्यम्। अथ तत् श्रुत्वा ब्राह्मणी परुषतरवचनैः तं भत्स्यमाना प्राह, कुतः ते दरिद्र्योपहतः दरिद्र्योपहत दरिद्र्य उपहतस्य इत्युक्ते निर्धनस्य भोजनप्राप्तिः कथं भवति इति परुषं परुषं वाक्यं वदति। तत् किं लज्जत्से इति अपि वदति। एतादृशवाक्यं वक्तुमपि किमपि बुद्धिरस्ति वा भवतः? किमपि लज्जा नास्ति वा इति एवं परुषतरं वाक्यं वदति पत्नी। तत् किं न लज्जसे एवं ब्रुवाणः? अपि च न मया तव हस्तलग्नया
हस्तलग्नया इत्युक्ते पत्नीरूपा इति भार्यरूपया भार्यरूपतया किञ्चित् क्वचिदपि लब्धं सुखम् इति परुषतरं वाक्यं वदति। एतत् कविः कथं वदति चेत् बहुषु गृहेषु एतादृशपरुषवचनं भवति इति कारणात् कवयः तथा वदन्ति तेषां कृत्येषु। अपि च पुनः किं वदति, इतोपि परुषतरं वाक्यं वदति सा, न मिष्टान्नस्य स्वादनम् इत्युक्ते कदापि उत्तमोत्तम रुचिकरं भोजनम् उपविश्य कदापि खादितवती अहं, कदापि नासीत् तथा रुचिकरम् आनन्दकरं मिष्टान्नस्य आस्वादनं न कदापि इति वदति। पुनः वदति सा, न च हस्तपादकण्ठादिभूषणं, क्वचित् मम आभूषणमपि अस्ति वा, अलङ्कारमपि अस्ति वा, तदपि नास्ति। इत्युक्ते भवान् अतीव निर्धनः इति वदति। एवम् अग्रे अपि निर्धनस्य कथं जीवनम् इति अग्रे अपि कविः एषः विष्णुशर्मा अपि निरूपयति अग्रे। तत् महत् आश्चर्यमस्ति, हिरण्यकः वदति तत् सर्वम्। अग्रे तत् पश्यामः। तत् श्रुत्वा भयत्रस्तोऽपि विप्रः, सः इदानीं परुषतरं वाक्यं श्रुत्वा किञ्चित् भयत्रस्तः भवति सः, यतोहि अतिथिः अपि पार्श्वे भवति, दत्तावधानः शृणोति वा न शृणोति वा इति तथा भयं भवति किल। भयत्रस्तः अपि विप्रः मन्दं मन्दं वदति, यद्यपि भयत्रस्तः तथापि मन्दं मन्दं वदति। किं वदति, हे ब्राह्मणी, नैतत् युज्यते वक्तुं, नैतत् वक्तुं युज्यते इत्युक्ते न युज्यते इत्युक्ते एतत् सर्वम् असमीचीनम्, एतत् तथा न वक्तव्यम् इति सः तत्र वदति। तर्हि हा, नैतत् युज्यते वक्तुम् इति वदति। उक्तं च ग्रासादपि तदर्थम्, अत्रैव वयं पठन्तः आस्म गतवर्गे। ग्रासादपि तदर्थम् इत्युक्ते ग्रासम् इत्युक्ते यत् यत् परिमाणं हस्तेन यत् परिमाणं भवति मुखे एकं खादनविषयः यत् किमपि, ग्रासादपि तदर्थं च कस्मान्न दीयते अर्थिषु, याचकेषु यत्र दानं भवति, यत्र स्वीकर्तुं सिद्धाः भवन्ति, तेषु अर्थिषु किमर्थं न दीयते, ग्रासादपि तदर्थं किमर्थं न दीयते, यतोहि ऐश्वर्यं कदा इच्छानुरूपं भवति। धनमस्ति चेत् इतोपि अ, वाञ्छाः इच्छाः एव वर्धन्ते किल, कदापि धनं न पर्याप्तं भवति इति अर्थः अस्ति अत्र। विभवः इत्युक्ते ऐश्वर्यं, विभुः विभवः ऐश्वर्यं कदा इच्छानुरूपः भविष्यति, अथवा कदा भविष्यति, कस्य भविष्यति, कस्यापि ऐश्वर्यं तथा न भवति किल लोके। यद्यपि ऐश्वर्यमस्ति चेत् न पर्याप्तं भवति इच्छानां पूर्णं कर्तुं ऐश्वर्यस्य, तथा न भवति इति। इच्छानुरूपः विभवः कदा कस्य भविष्यति, कदा विभवः, कदा ऐश्वर्यम् इच्छानुरूपं भवति, कस्य ऐश्वर्यम् इच्छानुरूपं भविष्यति इति पृच्छति। इत्युक्ते कदापि न भवति। अतः यत् किञ्चित् अस्ति अस्माकं समीपे तस्य दानमेव कर्तव्यम्। एतदेव उत्तमोत्तमलक्षणं, पुण्यदायकं, भूमौ अपि स्वर्गे अपि, इह अपि अमुत्र अपि इति अर्थः अस्ति अत्र। ग्रासादपि तदर्थं कस्मान्न दीयते अर्थिषु, इच्छानुरूपो विभवः कदा कस्य भविष्यति इति एकम्। पुनः ईश्वराः भूरिदानेन यल्लभन्ते फलं किल, दरिद्रः तच्च काकिन्या प्राप्नुयादिति न श्रुतिः। न श्रुतिः इत्युक्ते अस्माकं, नः इत्युक्ते अस्माकं, श्रुतिः अस्माकं परम्परया किं श्रुतं चेत्, यदि आ, धनिकाः, ईश्वरः अत्र इत्युक्ते धनिकाः, धनिकाः बहुधनं दानं कुर्वन्ति किल, भूरिदानेन, बहु, भूरि इत्युक्ते बहु, भूरिदानेन यत् पुण्यं लभते,
लभन्ते ते धनिकाः ईश्वराः भूरि दानेन यत् पुण्यं फलं यत् पुण्यं लभते फलं लभन्ते किल तत् किल दरिद्रः केवलं पैसा एक पैसा इत्युक्ते काकिन्या इत्युक्ते एकम् एकं पेन्नी इति एकं काकिन्या प्राप्नुयात् इति न श्रुतिः इति वदति इत्युक्ते किञ्चित् ददाति चेत् दरिद्रः समानफलं भवति इति अस्ति काकिन्या प्राप्नुयात् तत् फलमेव यत् यत् यल्लभन्ते इत्युक्ते यत् लभन्ते धनिकाः तत् प्राप्नुयात् इति काकिन्या तच्च इति अस्ति दरिद्रः तत् च काकिन्या प्राप्नुयात् इत्युक्ते अल्पेन व्ययेन दरिद्रः बहु पुण्यं सम्पादयति इति अस्ति इत्युक्ते दरिद्रस्य अपि तत्र विशेषः अस्ति इति अर्थः दानम् अपि मुख्यम् इति तत्र अर्थः दाता लघु अपि सेव्यः भवति इत्युक्ते पूज्यः भवति दाता लघु अपि सेव्यः भवति न कृपणः महान् अपि समृद्ध्या दानं न करोति कृपणः सर्वं चयनमेव करोति कृपणः महान् अपि समृद्ध्या इत्युक्ते धनसञ्चयेन समृद्धिरपि चेदपि कृपणः कदापि पूज्यः न भवति सेव्यः न भवति दाता लघुरपि सेव्यः भवति इति अपि वयं गतवर्गे दृष्टवन्तः यथा कूपोऽन्तः स्वादुजलः प्रीत्यै लोकस्य समुद्रः न समुद्रः कूपः भवति लघु भवति जलं परन्तु पातुं योग्यं भवति जलं परन्तु समुद्रः भवति तत्र लवणयुक्तं जलं पातुं योग्यं न भवति तथैव कृपणस्य समीपे धनं भवति परन्तु उपयोक्तुं न शक्यते किल दाता लघुरपि यथा कूपः लघुरपि तत्र दानं भवति उपयोगं भवति अन्येषां जनानाम् उपयोगं भवति यथा कूपोऽन्तः स्वादुजलः प्रीत्यै लोकस्य लोकस्य सर्वेषामपि प्रीत्यै प्रीतिं जनयति सेवाभावं जनयति प्रशंसं जनयति तत्सर्वम् अतः दानं मुख्यं दानस्य प्रामुख्यम् अत्र वदति परन्तु सन्दर्भेण कथामाध्यमेन स्थापयति कविः अस्माकं लाभाय इति अस्ति अत्र पञ्चतन्त्रम् अग्रे तथा च अकृतत्यागं महिम्ना मिथ्या किं राजराजशब्देन गोप्तारं न निधीनां कथयन्ति महेश्वरं विबुधाः इति अस्ति अत्र न कथयन्ति अत्र न निधीनां गोप्तारः इति कुबेरः इति अस्ति अत्र निधीनां गोप्तारः इत्युक्ते धनानाम् ईशः एषः अस्ति तस्य नाम कुबेरः अस्ति त्यागं तस्य नास्ति सर्वेषां धनं न वितरति कुबेरः इति अकृतत्यागं महिम्ना इत्युक्ते त्यागं तत्र न करोति इति मिथ्या किं राजराजशब्देन एषः कुबेरः राजराजः इति अस्ति तस्य नाम परन्तु न कोऽपि तं महेश्वरः इति न वदन्ति इत्युक्ते सः महेश्वरः इति न वदन्ति कोऽपि न न कथयन्ति महेश्वरम् इति निधीनां गोप्तारं न कथयन्ति महेश्वरं विबुधाः इत्युक्ते पण्डिताः ज्ञानिनः तथा न वदन्ति इति अस्ति इत्युक्ते एवं सदा दानपरीक्षीणः शस्तः एव करीश्वरः अदानः पीनगात्रोऽपि निन्द्य एव हि गर्दभः पुनः अत्र करीश्वरः इत्युक्ते गजः गजानां नायकः गज गजानां नायकः किं करोति सर्वदा सर्वेषां पालनं करोति ददाति अन्येषां कृते किमपि ददाति सन्तोषेण ददाति ह्रीङ्कारं कृत्वा ददाति परन्तु गर्दभः कदापि कस्मैचित् अपि किमपि न ददाति पीनगात्रोऽपि बहु सुन्दरं दृश्यते अपि गर्दभः निन्द्यः एव
इत्युक्ते निन्दास्पदम् एव प्राप्नोति गर्दभः, परन्तु सदा दानपरीक्षीणः शस्तः एव, इत्युक्ते प्रशस्तः प्रशंसनीयः एव करीश्वरः इति अस्ति। एवं बहुविधं दानस्य महिमा, दानस्य प्रशंसा कथं भवति लोके इति अत्र कविः निरूपयति। अग्रे अत्रापि तथैव अस्ति। अन्यत् उदाहरणमस्ति अत्र। किमर्थं चेत् सुशीलोऽपि सुवृत्तोऽपि सुन्दरमपि घटः याति अदानात् अधः, याति अदानात् अधः इति अस्ति। घटः जले पतति, परन्तु कर्कटी एकः वस्तुविषयः, कुब्जा अपि काणापि दानात् सर्वेषां ददाति, तथापि सर्वदा उपरि एव तिष्ठति जलस्य इति पूर्वकाले कर्कटी घटः उदाहरणं तत्र अस्ति जले। तदपि कः उन्नतम् उन्नतं गच्छति शीलेन, कः अधोगतिं प्राप्नोति, हू बिकम्स् सक्सेस्फुल्, हू बिकम्स् अनसक्सेस्फुल् इत्यपि अस्ति। सर्वदा दानशीलं मुख्यमिति एव। यच्च यत् चञ्चलमपि, यत् चञ्चलमपि जलदः, आ, यत् यत् तत्, आ, अत्र पश्यामः किञ्चित्, तत्र स्पष्टं भवति, पदं किम् अस्ति इति स्पष्टं भवति। पुनः कुब्जापि कारणं, यच्च जलम्, अस्तु अत्र पश्यन्तु। यच्छन्, यच्छन्, यच्छन् इति, यच्छन् जलमपि इति अस्ति, यच्छन् जलमपि इति अस्ति। यच्छन् जलमपि जलदः, जलदः इत्युक्ते मेघः। आम्, जलं यच्छति किल, ददाति, यच्छति इत्युक्ते ददाति। यच्छन् जलमपि जलदः इत्युक्ते मेघः वल्लभताम् एति सकललोकस्य, सकललोकस्य प्रीतिं प्राप्नोति एषः मेघः। किमर्थं चेत् जलं ददाति सर्वेषामपि, आ, सर्वेषामपि एवं सहायं करोति इति जलदः नित्यं। परन्तु सूर्यः भवति, मित्रः सूर्यः भवति, सर्वदा वीक्षितुमपि न शक्नुमः वयं। किमर्थं चेत् तस्य करः इत्युक्ते किरणानि, किरणानि प्रसारितः भवन्ति, इत्युक्ते प्रसारितकिरणानि यत्र सूर्यस्य भवति, तं वीक्षितुं, तानि किरणानि यदा मुखे पतति अस्माकं, तं सूर्यं वीक्षितुं वयं शक्नुमः वा? न शक्नुमः किल। परन्तु यदा मेघः वर्षं ददाति, जलं ददाति उपयोगाय, तदा प्रीतिं जनयति, द्रष्टुमपि वयं शक्नुमः किल, आनन्दं भवति। अत्र उदाहरणमस्ति, तथैव यः दानं करोति तं प्रीत्या वयं पश्यामः, परन्तु यः याचनं करोति, याचनम् इत्युक्ते प्रसारितकरः, करम् अग्रे प्रसार्य याचनं भवति, तत्र वयं द्रष्टुं न शक्नुमः किल, न वीक्षितुं शक्नुमः, इत्युक्ते अन्यत्र पश्यामः वयम् इति अर्थः। अत्र सूर्यः अपि पूज्यः एव, परन्तु उपमानं तथा अस्ति, कवेः वर्णनं तथा अस्ति, परन्तु एवमस्ति। इत्युक्ते दानं यः करोति तस्य प्रशंसा कथं भवति, दानं न करोति, याचनं यः करोति तस्य द्रष्टुं वयं तथा कथं न शक्नुमः इति कविः अत्र वर्णनं करोति। बहु सुन्दरमस्ति अत्र विष्णुशर्मणः वर्णनं। बहुत्र तस्य ग्रन्थस्य आदौ अपि वदति सः, सरस्वती विनोदार्थम् अहम् एतत् सर्वं लिखामि, पाठयामि इति वदति विष्णुशर्मा। अतः तस्य अस्ति प्रतिभा, कथं वर्णनं, वर्णस्य प्रतिभा आसीत्। अस्तु अग्रे गच्छामः। एवं ज्ञात्वा दारिद्र्य अभिभूतैरपि स्वल्पात् स्वल्पतरं काले पात्रे च देयम्
एतत् इदानीं इदानीं संक्षेपरूपेण वदति यत् पूर्वं सर्वमुक्तं दारिद्र्य अभिभूतैरपि इत्युक्ते ग्रासात् ग्रासार्धमपि दातुं वयं शक्नुमः इति पूर्वं ब्राह्मणीं वदति किल। एवं ज्ञात्वा दारिद्र्य अभिभूतैरपि स्वल्पात् स्वल्पतरं काले पात्रे च देयं दानं कर्तव्यं देयम् इत्युक्ते कथं काले पात्रे च इत्युक्ते यः समर्थः भवति समर्थानां दानं पात्राणां दानं सम्यक् यस्मिन् काले दातव्यं तस्मिन् काले यस्मिन् जने दानम् उचितं तस्मिन् एव जने न तु सर्वेषां सत्पात्रम् इत्युक्ते सज्जन यत्र भवति तत् महती श्रद्धा देशे काले यथोचिते यद्दीयते विवेकज्ञैः तद् अनन्ताय कल्पते इति अस्ति। इत्युक्ते देशे काले पात्रे च सत्पात्रमपि यत्र महती श्रद्धा आ, यथोचिते यथा उचितं यद्दीयते विवेकज्ञैः तद् अनन्ताय कल्पते इत्युक्ते अनन्तपुण्याय कल्पते इति अस्ति। तथा च अतितृष्णा न कर्तव्या एतदपि नीतिशास्त्रस्य कानिचन वाक्यानि उत्तमानि वाक्यानि सन्ति अत्र उदाहरणम् अतितृष्णा न कर्तव्या इति अस्ति। इत्युक्ते अतीव तृष्णा न कर्तव्या अतीव लोभः मास्तु इति परन्तु जीवने तृष्णाम् अपि नैव परित्यजेत् इति अपि अस्ति। सम्पूर्णतया तृष्णामपि नैव परित्यजेत् इति नीतिशास्त्रे अस्ति परन्तु वेदान्तशास्त्रे तु इच्छा सर्वं निवार्य भगवतः एव अर्पणमिति वेदान्तशास्त्रे भिन्नमस्ति परन्तु नीतिशास्त्रे लोकव्यवहारे कथं जीवनीयमिति अत्र किञ्चित् भिन्नमस्ति। अतितृष्णा न कर्तव्या तृष्णां नैव परित्यजेत् इति अस्ति। अतितृष्णाभिभूतस्य शिखा भवति मस्तके इत्युक्ते बहुविध कष्टानि भवन्ति इति अस्ति। यस्य अतितृष्णा भवति तस्य बहु कष्टानि भवन्ति शिखा मस्तके भवति चेत् तत् तस्य कष्टानि भवन्ति केशानाम् इति किञ्चित् अस्ति। ब्राह्मणीयाः कथमेतत् इति पृच्छति इतोपि विवरणयतु सम्यक् इति वदति ब्राह्मणी। तदा ब्राह्मणः पतिः कथां वदति इदानीम् अग्रे कथा अस्ति। अस्ति कस्मिंश्चित् वनोद्देशे कश्चित् पुलिन्दः पुलिन्दः इत्युक्ते वने निवासं कुर्वन्ति किल जनाः ते कथं जीवन्ति ते वने एव यत् लभते तत् खादित्वा तत्रैव ते जीवनं कुर्वन्ति उदाहरणं वृक्षेषु वा अथवा मृगाणां मृगाणाम् एव बाणं चापम् इत्यादि कृत्वा मृगाणामेव भोजनं भवति तेषाम्। एवं पुलिन्दः इति कश्चित् अस्ति इत्युक्ते वने ये जीवन्ति ते पुलिन्दाः इति भवन्ति इत्युक्ते गुहासु वनेषु तस्मिन् स्थाने ये जीवन्ति नगरजीवकः न इति अर्थः अस्ति पुलिन्दः इत्युक्ते। अस्ति कस्मिंश्चित् वनोद्देशे कश्चित् पुलिन्दः स च पापर्धि कर्तुं वनं प्रति प्रस्थितः तत् किञ्चित् सम्यक् पश्यामः भाष्यं मध्ये स्पष्टार्थम् अतितृष्णा न कर्तव्या भाष्यं पश्यन्तु भवन्तः अपि अतितृष्णा न कर्तव्या तृष्णां नैव परित्यजेत् इति देयं प्रदातव्यमेव यद्दीयते यत् किञ्चिदपि वस्तु प्रदीयते अनन्ताय भवति इति भावः तृष्णा लोभः अग्रे कश्चित् पुलिन्दः इत्युक्ते शबरः इति अपि अपरं पदमस्ति शबरः इति अस्ति वनोद्देशे इत्युक्ते वनप्रदेशे
पापर्धिम् इत्युक्ते आखेटक्रियाम् इत्युक्ते हण्टिङ्ग् इत्यादि। प्रसर्पता गच्छता इत्युक्ते तत्र गच्छता हण्टिङ्ग् कर्तुं, तत्र पापार्थं कर्तुम् इत्युक्ते आहारार्थं यत् कर्तुं वनं प्रति प्रस्थितः। अथ तेन प्रसर्पता महान् अञ्जनपर्यन्तशिखराकारः क्रोडः समासादितः। तदपि अत्र पश्यन्तु। अञ्जनपर्वतशिखराकारः इत्युक्ते कज्जलगिरिशिखराकारः दीर्घः कृष्णवर् कृष्णवर्णश्च इति भावः। शिखराकारः इति अस्ति। एकः जन्तुः तत्र गच्छति इति अर्थः अस्ति। तस्य जन्तोः वर्णनमस्ति अत्र। क्रोडः समासादितः इति अस्ति। जन्तुः यदा सः वने पापार्थम् इत्युक्ते हण्टिङ्ग् तदर्थं मृगयार्थं गच्छति, तदा तत्र शूकरः प्राप्तः। शूकरः इत्युक्ते पिग्, द फारेस्ट् वैल्ड् पिग् इति भवति किल, तद् शूकरः। शबरः इत्युक्ते पुलिन्दः। शबरः इत्युक्ते पुलिन्दः। शूकरः इत्युक्ते वैल्ड् बोर्। तयोः कथा अस्ति इदानीं। तत्रापि अस्ति शबरशूकरकथा इति अस्ति अत्र। यत्र शबरशूकरकथा इति दृश्यते तत्र भवन्तः इदानीं जानन्ति। इत्युक्ते शबरः इत्युक्ते किं, शूकरः इत्युक्ते किम् इति भवन्तः जानन्ति। परन्तु तत् शूकरस्य आकारं कथं भवति? महान् अञ्जनपर्वत इत्युक्ते यत्र पर्वतस्य वर्णः कृष्णः भवति। अञ्जनम् इत्युक्ते अतीव ब्लाक्, डार्क् ब्लाक् इति अञ्जनम्। तत्र अञ्जनपर्वतशिखराकारः इत्युक्ते लैक् the top of the black mountain, like that, so black, like महान् अञ्जनपर्वतशिखराकारः क्रोडः तत्र आगच्छति। यत्र एषः भवति पुलिन्दः भवति, शबरः भवति पुलिन्दः, तत्र क्रोडः आगच्छति। तत्र समासादितः प्राप्तः। तत्र तं दृष्ट्वा कर्णान्ताकृष्ट, इदानीं बाणः चापः भवति तस्य हस्ते, तत् किम् आकृष्य भवति किल। कथम् आकृष्यति चेत् अतीव बलात् कर्णपर्यन्तम् आकृष्यति हस्तेन बाणं। कर्णान्ताकृष्ट निशितसायकेन, सायकः इत्युक्ते बाणेन, निशितम् इत्युक्ते अतीव शार्प् इति निशितम्। सायकेन बाणेन समाहतः इत्युक्ते तस्य wild boar, it has little, what do you call those, horn, two couple of horns will be there for wild boars, white horns iti, couple of them will be there in front of its face, mouth. Samahatah, so he killed that krodah sa tat shukarah. Samahatah इत्युक्ते हतः इति, मारितः सः। तेनापि तेनापि इत्युक्ते शूकरेण, शूकरे अत्र अस्ति किल, शूकरः अस्ति किल, शूकरेण अपि तेनापि कोपाविष्टः भवति। सः कोपाविष्टः भवति शूकरः। तेन कोपाविष्टेन चेतसा, तादृशचेतसा किं करोति सः शूकरः? पुलिन्दं मारयति। कथं मारयति चेत् बालेन्दुद्युतिना, यथा नूतनं नूतनं चन्द्रः उदयम्, इन्दु इत्युक्ते चन्द्रः उदेति, तस्य द्युतिः कथं भवति चेत् श्वेतवर्णद्युतिः भवति तस्य। तथा दंष्ट्राग्रेण इत्युक्ते दंष्ट्राग्रेण तत् अग्रे दंष्ट्राणि भवन्ति। ओ प्रायः दंष्ट्रं स्यात्, something, maybe the teeth that comes out, or horn, whatever that is, damshtragrena, किं भवति, पुलिन्दस्य उदरः पाटितः भवति। इत्युक्ते धावनेन, तस्यापि धावनेन
मरणसमये धावनमपि अतीव कष्टं भवति किल। तेन तस्य उदरः पाटितः भवति, इत्युक्ते टीर् अपार्ट् द स्टमक् आफ् दिस् पुलिन्दः भवति। सो पुलिन्दः यदा तस्य उदरः पाटितः भवति जन्तुना, तदा किं भवति, तस्यापि मरणं भवति। गतासुः, गतासुः इत्युक्ते मृतः, एषः अपि पुलिन्दः मृतः। गतासुः भूतले अपतत्। इदानीं शबरः पुलिन्दः अपि भूतले अपतत्, सः अपि मृतः, शूकरः अपि मृतः, शबरः अपि मृतः। तस्मिन्नेव समये अथ सो इति तस्मिन्नेव समये लुब्धकम् इत्युक्ते पुलिन्दं, व्याधः किल, व्याधः लुब्धकं, यः लुब्धकं व्यापाद्य शूकरः अपि, व्यापाद्य इत्युक्ते मारयित्वा, व्यापय व्यापादयति इत्युक्ते मारयति इति, यथा मृतः भवति तथा व्यापादयति, व्यापाद्य शूकरः अपि, लुब्धकं व्यापाद्य शूकरः अपि चरप्रहारवेदनया, शर इत्युक्ते बाणः, सायकः, प्रहार इत्युक्ते बाणेन प्रहरति किल सः, तेन वेदना भवति किल। इदानीं कस्य, शूकरस्य वेदना भवति, तया वेदनया पञ्चत्वं गतः, इत्युक्ते गतासुः एषः अपि, कः, शूकरः अपि, शूकरः अपि वैल्ड् बोर् अपि मृतः, पञ्चत्वं गतः इत्युक्ते मृतः। एतस्मिन् अन्तरे तस्मिन्नेव काले कश्चित् आसन्नमृत्युः शृगालः अपि तत्र आगच्छति। इत्युक्ते तस्यापि तावत् मृत्युसमीपम् आगच्छति शृगालः अपि इति अर्थः, यथा द्वयोः। इदानीं शृगालः अपि किं करोति तस्मिन्नेव समये, इतस्ततः निराहारतया पीडितः, आहार आहारं कुत्र अस्ति इति अन्वेषणं कृत्वा कृत्वा निराहारतया, निराहारता प्राप्नोति सः शृगालः, तया निराहारतया पीडितः भवति। सः शृगालः तथा पीडितः परिभ्रमति किल, परिभ्रमति, परिभ्रमन् तं प्रदेशम् आगच्छति, तं प्रदेशम् आजगाम इत्युक्ते आगच्छति। यावत् वराहपुलिन्दौ, यावत् वराह इत्युक्ते एषः शूकरः, वैल्ड् बोर्, वराहः पुलिन्दौ द्वौ अपि पश्यति। इदानीं शृगालः एतौ द्वौ पश्यति, वराह पुलिन्दौ, शबरशूकरौ इति, शूकरशबरौ द्वौ अपि पश्यति एषः शृगालः। यावत् पश्यति तावत् प्रहृष्टः भवति, इत्युक्ते इदानीं भोजनं प्राप्तम् इति प्रहृष्टः भवति। पुनः व्यचिन्तयत् इत्युक्ते विचिन्तयति, पुनः चिन्तयति, भोः सानुकूलः मे विधिः, इत्युक्ते कदाचित् विधिः अपि अनुकूलः भवति, इत्युक्ते विना आयासेन भोजनं प्राप्तं। बहु आयासम् आवश्यकं किल, भोजनं सर्वदा तावत् सुखेन न प्राप्नोति किल। अतः बहु अनुकूलेन प्राप्तं भोजनं सानुकूलः मे विधिः, इदानीं मम भाग्यं सानुकूलम् अस्ति इति चिन्तयति, विधिः इति सानुकूलं मे चिन्तयति, तेन एतदपि चिन्तितं, तेन एतत् अपि अचिन्तितम्, अचिन्तितम् इत्युक्ते भोजनं यत् अस्ति इदानीम् अचिन्तितं भोजनम् उपस्थितम् इति अस्ति, इत्युक्ते साक्षात् भोजनम् एवम् आगच्छति अग्रे इति, तत् अचिन्तितम् अपि, एतस्य भोजनमपि न चिन्तितं किल।
साधु साधु इति सन्तोषं प्रहृष्टं प्रकटयति शृगालः। पुनः वदति अथवा साधु इदमुच्यते, यत्र यत्र साधु इदमुच्यते इत्युक्ते तत्र तत्र सुभाषितं भवति। विष्णुशर्मा किञ्चित् अस्माकं बोधनं बोधयति अपि। अकृते अपि उद्यमे पुंसाम् अन्यजन्म कृतं फलं शुभाशुभं समभ्येति विधिना सन्नियोजितम्। इदानीम् अकृते अपि उद्यमे, इदानीं तत्र उद्यमः नासीत् किल। इदानीं शृगालस्य उद्यमः अस्ति वा? नास्ति। इत्युक्ते अकृते अपि उद्यमे पुंसां फलं कथं भवति इत्युक्ते अन्यजन्म कृतं यत् कृतं भवति तस्य एव इदानीं फलं भवति इति शृगालः इदानीं वदति। किमर्थं चेत् शुभं वा अशुभं वा कथं समभ्येति इत्युक्ते विधिना एव सन्नियोजितं। नियोजितम् इत्युक्ते तत्र विधिना एव स्थापनं भवति। कथं भवति चेत् पूर्वकृतं कर्मणा एव तत् फलं सिद्ध्यति इति सारांशः श्लोकस्य। एतदेव अत्र नीतिशास्त्रे कृष्णशर्मा अस्मान् बोधयितुं प्रवर्तते। अत्र मध्ये मध्ये एवं स्थापयति सुभाषितम्। यस्मिन् देशे यस्मिन् काले यस्मिन् वयसि इत्युक्ते वयसि यस्मिन् देशे च काले च वयसा यादृशेन च कृतं पुण्यं वा पापं वा शुभाशुभं कर्म तत् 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 तथा तेन भुज्यते इति अस्ति। इदानीं किमर्थमहम् एवं भुञ्जे इत्युक्ते इदानीं किमर्थम् आनन्दम् अनुभवामि इत्युक्ते पूर्वकृतं शुभं कार्यमिति। इदानीं किमर्थं कष्टम् अनुभवामि इत्युक्ते पूर्वकृतम् अशुभं कर्म इति तत्र सारांशः। अतः सर्वेषु कालेषु सर्वेषु प्रदेशेषु सर्वेषु अ, वयस् यस् किमपि अस्माकं कालः भवति, या सर्वदा अपि अ, शुभं दानम् इत्यादि कर्तव्यम् इत्येव अत्र सारांशः। यस्मिन् देशे च काले च वयसा यादृशेन च कृतं शुभाशुभं कर्म तत् तत् तथा तेन भुज्यते जनः इति। अस्तु। तदहं तस्मात् अहं तथा भक्षयामि यथा। इदानीं भोजनं प्राप्तम्, अचिन्तितं सम्यक् भोजनं प्राप्तम् अत्र। अतः अहं कथं भक्षयामि इति चिन्तयति एषः शृगालः। किं चिन्तयति? तदहं तथा भक्षयामि यथा बहूनि अहानि मे प्राणयात्रा भवति। इत्युक्ते बहु दीर्घकालं बहूनि दिनानि यथा भवति, दीर्घकालं प्राणयात्रा भवति तथा अहं भक्षयामि अनुभवामि इति वदति शृगालः। तत् तावत् एवं स्नायुपाशं धनुष्कोटिगतं भक्षयामि। प्रथमं किं भवति? तत्र धनुः भवति। धनुः धनुः भवति। धनुषः अग्रभागे इत्युक्ते धनुष्कोटि इति अस्ति। अग्रभागे किञ्चित् तत्र भोजनं भवति वराहस्य। इत्युक्ते तत्र अ, वराहस्य मांसभोजनं किमपि तत्र लग्नं भवति। तत् प्रथमं भक्षयामि इति चिन्तयति एषः शृगालः। उक्तं च शनैः शनैः च भोक्तव्यं स्वयं वित्तम् उपार्जितं। यदा धनमपि भवति, बहु धनं भवति, बहूनि दिनानि यथा प्राणयात्रा भवति तथा जीवने जनाः अपि कुर्वन्ति किल। तदेव अत्र वदति वित्तम् उपार्जितं चेत्, वित्तचयनं भवति चेत् शनैः शनैश्च भोक्तव्यं किल। स्वयं वित्तम् उपार्जितं रसायनमिव।
रसायनमित्युक्ते औषधमपि शनैः शनैः प्रतिदिनं किञ्चित् किञ्चित् पातव्यं स्वीकर्तव्यं भवति इति तत् प्राज्ञैः इत्युक्ते उत्तमजनैः विज्ञानिभिः इति अस्ति प्राज्ञैः परन्तु हेलया न कदाचन इत्युक्ते अश्रद्धया हेलया सर्वम् एकस्मिन् दिने एव व्ययं करोमि सर्वम् एकस्मिन् एव पिबामि अथवा धनं सर्वम् अनुभवामि इति न कर्तव्यं किल हेलया न कदाचन इति अस्ति शनैः शनैश्च भोक्तव्यं स्वयं वित्तमुपार्जितं रसायनमिव प्राज्ञैः हेलया न कदाचन इति अस्ति इति एवं मनसा निश्चित्य चापचटितकोटिं मुखमध्ये प्रक्षिप्य स्नायुं भक्षितुं प्रवृत्तः भवति एषः शृगालः तत्रापि किञ्चित् भवन्तः पश्यन्तु तत्र स्पष्टार्थम् अत्र अस्ति भाष्यमध्ये अपि स्पष्टमस्ति हेलया हेलया इत्युक्ते त्वरया न इति भावः त्वरया इति न भावः इति अस्ति अत्र हेलया न कर्तव्यम् इत्युक्ते तत् स्नायुपाशम् इत्युक्ते धनुर्ज्यां धनुष्कोटिगतं धनुष्कोणस्थं कोणं धनुषः कोणम् इति धनुष्कोटिगतम् इति भोक्तव्यम् इति चिन्तयति बहूनि अहानि इत्युक्ते बहुदिनानि इति अस्ति प्राणयात्रा इत्युक्ते जीवनवृत्तिः इति एकम् एवं समानार्थकपदानि तत्र सन्ति अ, वयसा इत्युक्ते अवस्थाया तत् अग्रे अस्ति इत्येवं मनसा निश्चित्य चापचटितां कोटिम् इति अस्ति चापचटिताम् इत्युक्ते चापलग्नाम् इति अस्ति इत्युक्ते चटिताम् इत्युक्ते तत्र लग्नां कोटिं कोटिम् इत्युक्ते अटनीं धनुष् धनुषस्य धनुषः अग्रभागे स्नायुम् इत्युक्ते मौर्वीम् इत्युक्ते तत् भोजनविषयं मांसविषयम् अस्ति तत् शिखावत् शिखासदृशी अ, तत् इदानीम् अहं केवलं चापचटितां कोटिम् इति दर्शयितुम् अत्र आगतवान् इत्युक्ते सम्यक्तया भवतां सर्वेषां सम्यक्तया तत् चापचटितकोटिं मुखमध्ये प्रक्षिप्य स्नायुं भक्षितुं प्रवृत्तः इदानीं तत् भक्षितुं प्रवृत्तः भवति सिद्धः भवति शृगालः ततश्च किं भवति त्रुटितः भवति धनुष्कोटि कोणं त्रुटितः भवति यदा धनुष्कोटि अग्रभागः त्रुटितः भवति तदा पाशे तालुदेशं विदार्य तालुदेशम् इत्युक्ते तस्य तालुप्रदेशं भवति किल तत् मुखे तालुप्रदेशं एषः बाणः धनुः तयोः भेदनेन त्रुटितसमये किं भवति तालुप्रदेशं शृगालस्य अ, विदारणं भवति यदा तस्य मुखस्य तालुप्रदेशस्य विदारणं भवति अ, भग्नं भवति तदा चापकोटिः मस्तकमध्येन निष्क्रान्ता भवति इत्युक्ते अ, तत् यत् अग्रभागं निशितं भवति शार्प् भवति तत् तस्य शृगालस्य मस्तकमध्येन निष्क्रान्ता भवति इट् गेट्स् स्टक् इन् इट्स् हेड् निष्क्रान्ता भवति दट् शार्प् एड्जस् आफ् दट् इन्स्ट्रुमेण्ट् आफ् द हण्टर्स् इन्स्ट्रुमेण्ट्स् तदा किं भवति शृगालस्य अपि मरणं भवति सोऽपि तत् वेदनया यदा तत् मस्तके तत् निशितं बाणचापं तत् सर्वं भवति तत् वेदना भवति तद् वेदनया तत् क्षणात् एव मृतः भवति सः शृगालः अतः अहं ब्रवीमि अतितृष्णा न कर्तव्या इति वदति
ब्राह्मणः ब्राह्मणीं वदति इत्युक्ते दानं किमर्थं कर्तव्यम् उक्तवान् अतितृष्णा तया अपि निधनम् अथवा नाशनं कथं भवति इति उक्तवान् एतत् सर्वं नीतिशास्त्रे अ, बोधः भवति विष्णुशर्मा अस्माकं सर्वेषां कथामाध्यमेन सः अतीव इत्युक्ते सुभाषितानि एतैः सुभाषितानि एतानि एतैः अपि अस्मान् सर्वान् बोधयति परन्तु तत्र वर्णनमपि अतीव यथा अस्माकं सावधानं भवति यथा अस्माकं इत्युक्ते श्रोतुमपि योग्यं भवति तथैव अत्र वर्णितमस्ति पञ्चतन्त्रे अतोऽहं ब्रवीमि अतितृष्णा न कर्तव्या इति स पुनरपि आह ब्राह्मणे न श्रुतं भवत्या इति वदति न श्रुतं वा भवत्या यत् आयुः कर्म च वित्तं च विद्यमेव च इत्युक्ते आयुः कर्म च वित्तं च इति विद्यानिधनमेव च पञ्च एतानि हि सृज्यन्ते पञ्च एतानि सृज्यन्ते कदा गर्भस्थस्य एव देहिनः यदा देही गर्भस्थः भवति वयं सर्वे अपि यदा गर्भे वयं प्रविशामः तदा एव निश्चितमस्ति एतत् सर्वम् आयुः निश्चितमस्ति कर्म निश्चितमस्ति वित्तं विद्या निधनमपि तत्सर्वमपि निश्चितमेव अस्ति किल इति वदति एषः ब्राह्मणः अथ एवं सा तेन प्रबोधिता ब्राह्मणी आह इदानीं ब्राह्मणी तेन पतिना प्रबोधिता सा किं वदति आह इत्युक्ते वदति किं वदति यदि एवम् अस्तु यदि एवं तत् इदानीम् अङ्गीकरोति किञ्चित् दानं कर्तुं ग्रासात् अर्धमपि किञ्चित् दानं कर्तुं सा अपि सिद्धा भवति सा ब्राह्मणी यदि एवं तत् अस्ति मम गृहे स्तोकतिलराशिः स्तोक इत्युक्ते किञ्चित् तिलम् इत्युक्ते तिल तिल भवन्तः जानन्ति किल तिलं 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 किं जानन्ति वा भवन्तः तिलं तिलानि आम् आं महोदय Sesame seeds. तैलम् अपि आ, तिल् इति वदति खलु Sesame seeds. सिसिमि सीड्स् किल एल्ले तिलानि कन्नडभाषायाम् एळ्ळु इति वदामः एल् इति वदति किल तदेव अस्ति तिलराशिः तत्र किञ्चित् अस्ति इति वदति सः धन्यवादः महोदय तिलराशिः इति तिलराशिः इत्युक्ते तैलानां राशिः भवति इत्युक्ते धान्यानां तिलधान्यानां राशिः भवति किञ्चित् स्तोकम् इत्युक्ते किञ्चित् भवति ततः तिलान् लुञ्चित्वा इदानीं किं भवति तिलस्य उपरि प्रथमं किञ्चित् शोधनं कर्तव्यं भवति किल तस्य यथा यथा तण्डुलान् अपि वयं शोधयित्वा अनन्तरम् अन्नं खादामः किल तत्रापि लुञ्चित्वा भवति इत्युक्ते तत् the surface that you have to remove the surface part of the grain to be able to eat तदेव लुञ्चित्वा इति भवति तिलान् लुञ्चित्वा प्रथमं तिलानि भवन्ति तिलानां लुञ्चनम् इत्युक्ते कुटित्वा इति भवति कुटित्वा इत्युक्ते सम्यक्तया that surface part you have to remove so that it is clean surface cannot be eaten so you have to remove that surface so that process is called kutanam kutitva lunchitva is what they say ततः तिलान् लुञ्चित्वा तिलचूर्णं कृत्वा तिलचूर्णेन ब्राह्मणं भोजयिष्यामि इति वदति इत्युक्ते यद्यपि किमपि नास्ति गृहे तथापि किञ्चित् तिलराशिः अस्ति गृहे
अतः अहं किं करोमि, तिलान् लुञ्चित्वा इत्युक्ते शोधनं कृत्वा तिलचूर्णं कृत्वा तिलचूर्णेन किञ्चित् भोजयिष्यामि ब्राह्मणम् इति चिन्तयति सा। इत्युक्ते ग्रासादपि अर्थं यत् किञ्चिदपि अस्ति तत् दानं करोमि इति सा चिन्तयति। ततः तद् वचनं श्रुत्वा ब्राह्मणः ग्रामं गतः। अस्तु, सम्यक् एव इति ग्रामं गतः सः। इदानीं सापि ब्राह्मणी तिलान् प्रथमं किं करोति, उष्णोदके स्थापयति। इस् प्रासेस् अस्ति, अत्र विधिः अस्ति, काचित् विधिः अस्ति। आम्, तिलान् उष्णोदकेन सम्मर्दयति, सम्मर्द्य पुनः कुटित्वा इत्युक्ते लुञ्छित्वा सूर्यातपे दत्तवती, सूर्यस्य आतपे स्थापयति। म्? तेन किं भवति, चूर्णम् अग्रे कर्तुं सुलभं भवति। एतत् सर्वं भोजनविषय रेसिपि अस्ति, एतत् सर्वं सूर्यातपे दत्तवती सा। अत्रान्तरे तस्मिन्नेव काले, अत्रान्तरे इत्युक्ते तस्मिन्नेव काले तस्याः गृहकर्म व्यग्रायाः, तस्याः इत्युक्ते ब्राह्मण्याः गृहकर्म भवति तस्यापि, तस्मिन् गृहकर्मणि व्यग्रा भवति सा किल। अतः गृहकर्म व्यग्रा सा, तस्याः गृहकर्म व्यग्रायाः तिलानां मध्ये किं भवति, तिलानां मध्ये इत्युक्ते कश्चित् सारमेयः, सारमेयः इत्युक्ते शुनकः, कश्चित् सारमेयः मूत्र उत्सर्गं करोति। सारमेयः किं जानाति, एतत् भोजनम् एतत् न भोजनम्, एतत् शुद्धम् अशुद्धं किं जानाति, सः किमपि न जानाति किल। अतः कश्चित् सारमेयः मूत्र उत्सर्गं करोति, चकार, तेन इदानीं तत् योग्यं न भवति किल, भोजनयोग्यं न भवति इदानीं। तं दृष्ट्वा सा चिन्तितवती, अहो, नैपुण्यं पश्य, पराङ्मुखी भूत्या विधेः, अहं पराङ्मुखी भूतस्य विधेः पश्य इति वदति, नैपुण्यं यदि एते तिलाः अभोज्याः कृताः इति अस्ति। इदानीम् एते तिलाः न भोज्याः किल, अभोज्याः कृताः इति अस्ति। तत् भाष्यमध्ये अपि किञ्चित् इतोपि स्पष्टार्थं वयं पश्यामः अत्र। हा, विधेः, विधेः इति इत्युक्ते अत्र पश्यन्तु, एतत् उपर्युक्तप्रकारेण प्रबोधित स्तोकः इत्युक्ते स्वल्पः, लुञ्चित्वा इत्युक्ते संशोध्य कुट्टयित्वा, इत्युक्ते पश्यन्तु, लुञ्चित्वा इत्युक्ते संशोध्य कुट्टयित्वा सम्मर्द्य प्रक्षाल्य उष्णोदकेन प्रक्षाल्य गृहकर्म व्यग्रायाः, गृहकर्मणि सक्तायाः सा, सारमेयः कुक्कुरः, नैपुण्यं वैदग्ध्यं कौशलमिति पराङ्मुखी भूतस्य इत्युक्ते विपरीतस्य। एतदेव अहं दर्शयितुम् अहम् अत्र आगतवान्। विधेः इत्युक्ते दैवस्य विधिः विपरीतं भवति चेत्, पराङ्मुखं भवति चेत् विधिः, अस्माकं सम्मुखं विधिः भवति चेत् सर्वं सम्यक् भवति किल, प्रत्येकं कार्यं सम्यक् भवति यदि विधिः अस्माकं सम्मुखं भवति चेत्। परन्तु यदा विधिः पराङ्मुखी भवति अस्माकं, तदा किं भवति, तिलाः अपि अभोज्याः कृताः। पश्य अहो नैपुण्यं विधेः, विधेः नैपुण्यम् इत्युक्ते यदा विधिः पराङ्मुखी भूतः भवति, तदा विधेः नैपुण्यं पश्य, यत् एते तिलाः अभोज्याः कृताः। तदहम् एतान् समादाय कस्यचित् गृहं गत्वा लुञ्चितैः
इत्युक्ते इदानीं लुञ्चितैः तिलैः अलुञ्चितान् आनयामि इति चिन्तयति सः। इत्युक्ते इदानीं चिन्तयतु पूर्वकाले किम् अभवत्, ते किमपि ददाति तदानीं सर्वदा धनस्य एव न ते वस्तूनि क्रीणन्ति। धान्यं दत्वा अन्यत् धान्यं स्वीकुर्वन्ति, तण्डुलान् दत्वा तैलान्, तत्र आसीत् किल पुरा एवं टरीफ्स् नास्ति तदानीं, परन्तु एतत् गूड्स् एक्स्चेञ्ज् भवति। लुञ्चितैः अलुञ्चितान् आनयामि इति चिन्तयति। इत्युक्ते इदानीं तस्य चिन्तनं पश्यन्तु भवन्तः सर्वे। लुञ्चिताः तिलाः सन्ति किल, यदि लुञ्चितान् तिलान् दास्यामि, अन्यान् पृच्छामि, अलुञ्चितान् uncleaned sesame seeds, give it to me. I'm giving you cleaned, polished seeds. You give me unpolished seeds. If she says that, it is easy to make that deal, no? It's an easy deal, right? So that's what she thinks. Because uh, because they're polished right now. They look polished. So that's what she wants to exchange for unpolished ones, and then she wants to use the unpolished ones. So that's what she thinks right now. तादमहि इतान् समादाय कस्यचित् गृहं गत्वा लुञ्चितैः अलुञ्चितान् आनयामि इति वदति। सर्वोऽपि जनः अनेन विधिना प्रदास्यति इति चिन्तयति सः। इति अत यस्मिन् गृहे अहं भक्षार्थं प्रविष्टः तत्र गृहे सापि तिलान् आदाय प्रविष्टा। इदानीं सः बृहस्फिक् एकस्मिन् गृहे भिक्षार्थं प्रविष्टः, पश् तत्र एव गच्छति एषा। इत्युक्ते एषा इत्युक्ते तत्रैव इति अर्थः अस्ति। भिक्षार्थं प्रविष्टा, तत्र गृहे सापि तिलान् आदाय प्रविष्टा विक्रयं कर्तुम्। तिलान् आदाय प्रविष्टा सा विक्रयं कर्तुम् इति अस्ति। अग्रे वयम् अग्रिमसप्ताहान्ते पश्यामः। इदानीं भवन्तः इदानीम् इतोपि अग्रे बहु सम्यक् अस्ति। अग्रे तत् वयम् अग्रिमसप्ताहान्ते पश्यामः। सः एकः बालः वदति कथं न कर्तव्यं, something that is very attractive and easy, something which looks too good, one should not do it इति अग्रे सः एतस्य गृहिण्याः बालः भवति, सः वदति अग्रे। पुनः सप्ताहान्ते वयम् इतोपि अग्रे पठामः, यत्र हिरण्यकः बहु सम्यक् वचनानि वदति। हिरण्यकः तदपि वयम् अग्रे पश्यामः। इदानीं किमपि वक्तुम् इच्छन्ति वा भवन्तः? न महोदय, सम्यक् अस्ति। अस्तु। इत्युक्ते बहुत्र कथाप्रवाहः वर्तते अत्र। So, स्मरणार्थं आरम्भे आसीत् खलु एतत् तैलं न कृष्णतैलं स्वीकृत्य कथं न न श्वेततैलं स्वीकृत्य कथम् एतत् कर्तुं आगतः इति प्रश्नः आसीत् खलु। इदानीं न स्मरामि। आमां सम्यक्। So, I mean, कथायां वयं निमग्नाः स्मः, अतः पूर्वं सत्यं किम् आसीत् इति सत्यं सत्यं तदासीत् इति अस्ति। तादृशं तृजः प्रश्नः आसीत् खलु। आम् आम् आम्। इत्युक्ते तिलैः लुञ्चितैः आसीत्। आं महोदय, तत् आसीत्। तत् कुत्र अस्ति? अहमपि एकवारं पश्यामि। बह्व्यः उपकथाः सन्ति। आमां सत्यं सत्यं, तदेव अहं स्मर्तुम् इच्छामि तावदेव। सम्यक् सम्यक्। तत्र चिन्ता नास्ति सहोदर।
कुत्र अस्ति भक्षयामि शनैः शनैश्च अस्ति ब्राह्मणेन इतोपि पूर्वम् इति स्यात् आयु पूर्वम् अस्ति आमाम् इतोपि चिन्ता नास्ति अग्रे नास्ति किल अग्रे नास्ति सत्यं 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 महोदय भवान् यत् उक्तवान् तत् सत्यं अत्र क्वचित् अस्ति अहं पश्यामि दृष्ट्वा भवन्तः अपि पश्यन्तु पूर्वम् अस्ति लुञ्चितैः अलुञ्चितान् क्रीणामि इति पूर्वमस्ति आम् तत् सत्यं कथं कथम् एतत् जातं किं कः सम्यक् एतत् सम्यक् करोति इति प्रश्नः आगच्छति प्रश्नः आगच्छति हाँ, तथा एव विस्ताररूपेण कथा आगच्छति आमाम्। सम्यक् सम्यक् पश्यामः तत् भवन्तः अपि पश्यन्तु कुत्र अस्ति इति पश्यन्तु कृपया अस्तु अग्रिमसप्ताहान्ते वयं ततः आरभ्य पुनः द्रक्ष्यामः अस्तु तदनन्तरं प्रत्येकस्य श्लोकस्य विषये किञ्चित् वदामि इति उक्तवान् आसीत् अलङ्कारविषये छन्दसः विषये च किञ्चित् पश्यामः इति परिचयम् आम् आम् तत् तत् सम्यक् अस्ति एतत् इदानीं मुद्रणमस्ति मुद्रणं स्थगयित्वा तत् कुर्मः यतोहि मुद्रणं सर्वेषां प्रवाहः भवति कथाप्रवाहः अपि भावप्रकटनं सम्यक् उक्तवती भवती तत् वयं किं कुर्मः आगामि कदाचित् स्थगयित्वा मुद्रणं स्थगयित्वा एतत् सर्वं वयं चर्चां कुर्मः तथा कुर्मः सम्यक् एव अस्तु तर्हि मङ्गलश्लोकेन ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्तिः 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 हरि ओम् नमो नमः धन्यवादः महोदय। पुनः धन्यवादः पुनः अत्र भव्या महोदय भवती